महागणाधिपतये नमः। गणानान्त्वः कृष्णमदो गणपतिर्जगज्गणपति प्रार्थने विनियोगः। गणानान्त्वा गणपतिं भवामहे कविं कवीनामुपवस्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नो दिविस्सीधसादनं निशसीद गणपते गणेशत्वामाहुर्विप्रथमं कवीनां नरते त्वत्क्रियते किञ्चनारे महामर्कं मघवन् चित्रमर्चा श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेर्भिर्वाजिनीवती दीनामवेत्रय्यवतु ओष्टाभिदानानकुलीदन्तैः परिवृदापविः सर्वस्यैवाच ईशानाचारुमा मिहवादयेति दिवाग्रसः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। श्रीमहागणाधिपतये नमः। सरस्वत्यै नमः। गुरुभ्यो नमः। श्रीपादवल्लभ नरसिंह सरस्वती श्री गुरुदत्तात्रेयाय नमः। ओं देवीं वाजमनीयन्त देवास्तान् विश्वरूपाः पशवो वदन्ति सा नो मन्त्रे शमोर्जन्द्राहण धेनुर्वागस्मान्नवसृष्टते। ओं केशवाय स्वाहा ओं नारायणाय स्वाहा ओं माधवाय स्वाहा ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं अदोक्षयाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं श्रीकृष्णपरब्रह्मणे नमः। ओं पृथिव्याः मेरो पृष्ठऋषिः कुर्मो देवता सुतलं छन्दः आसने विनियोगः। अनन्तासनाय नमः प्रणवस्य परब्रह्म ऋषि परमात्मा देवता दैवी गायत्रीश्छन्दः प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं स्वाहा ओं महा ओं जना ओं तवाह ओं सत्यं ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् मापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरों शुभे शोभनमुहूर्ते श्रीमहाविष्णुराज्ञया प्रवर्तमानस्य अद्य ब्राह्मणः द्वितीयवरार्ते स्वेदवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायव्यप्रदेशे कृष्णागोदावर्योः मध्यप्रदेशे ममाञ्जपण्डि लक्ष्मीनिवासगृहमस्तब्राह्मणाः हरिहरसन्निधौ स्वस्ति श्रीः क्रोधिनाम संवत्सरे उत्तरायणे शिशिरऋतु माघमासे कृष्णपक्षे द्वादशी अनन्तरं त्रयोदश्यां वासरावासरस्तु कुजवासर शुभवासर भौमवासर शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं गुणविशेषण विशिष्टायां शुभतिथौ शुभतिथौ अस्माकं सह कुटुंबानां सपरिवाराणां क्षेम स्थैर्य विजय अभय आयुः आरोग्य ऐश्वर्याभिवृद्ध्यर्थं दुष्टस्थानस्थिता बिंबग्रह ताराग्रह छायाग्रह दोषपरिहारार्थम् अनुकूल्यता सिद्ध्यर्थं मम शत्रु पराभवार्थं शत्रुकृत सर्वदुष्टप्रयोगा बाधनिवारणार्थं मम शरीराद्यावाहितः भूतग्रह प्रेतग्रह पिशाचग्रहाः कृत्रिमग्रह ब्रह्मराक्षसग्रह शाकिनीग्रह डाकिनीग्रह कामिनीग्रहाः मोहिनीग्रह छायाग्रह चोरग्रह सर्वग्रहबाधनिवारणार्थं भूतज्वरा प्रेतज्वरा पिशाचज्वराः ब्रह्मराक्षसज्वरा कृत्रिमज्वरा वातज्वराः पित्तज्वरा श्लेष्मज्वराः सन्निपात कायिकाज्वराः द्वायिकाज्वरा त्रायिकाज्वरः चातुर्विकज्वरः पक्षज्वरः
మాసజ్వర షణ్మాసజ్వర సంవత్సరాది సర్వజ్వర నివారణార్థం అక్షిశూల కుక్షిశూల కర్ణశూల శిరశూల పాదశూల కరశూల శల్యశూలాది సర్వరోగ నివారణార్థం రాజద్వారే రాజముఖే సర్వదా దిగ్విజయా సిద్ధ్యర్థం మమ శత్రువశీకరణార్థం హన్మద్దేవతాముద్దిశ్య మన్యుర్దేవతాః ప్రీత్యర్థం హన్మద్దేవతాముద్దిశ్య ప్రీత్యర్థం హనుమాన్మూలమంత్రసంపుటితాయ పాదార్థార్చరుచ సహిత అనులోమ విలోమ అనులోమేన మన్యసూక్తపారాయణం కరిష్యే తథాంగయంత్రశోధకం కరిష్యే అగ్నిత్తరాణాం కుర్యాత్ ప్రాణప్రతిష్ఠాపనం కరిష్యే కుర్యాత్ తతః సూక్తేన షోడశోపచారపూజాం కుర్యాత్ తత్యదాః హరిః ఓం యస్తే మన్యవిధద్వజ్రసాయకసహవోజ పుష్యతి విశ్వమానుషక్ సాశ్యామదా సమార్యంత్వయాయుజా సహస్కృతేన సహసా సహస్వతా ఓం మన్యుర్దేవతాన్మద్దేవతాయై నమః ధ్యాయామి. ఓం మన్యురింద్రో మన్యురేవాసదేవో మన్యుర్హోతా వరుణో జాతవేదాః మన్యం విష ఈలతే మానుషీర్యాః పాయినో మన్యు తపసా సజోషాః. ఓం మన్యుర్దేవతా హనుమద్దేవతాయై నమః. నవరత్నఖచిత దివ్యసింహాసనం సమర్పయామి. ఓం అభీమన్యో తవ సస్తవీయాన్ తపసాయుజ విజయే శత్రూన్ అమిత్రః వృత్రః దస్యః చ విశ్వావసూన్యాభరాత్వన్నాః. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. పాదయోః పాద్యం సమర్పయామి. ఓం త్వం విమన్య అభిభూత్యోజాః స్వయంభూర్భమో అభిమాతిషాః విశ్వచర్షనిస్సౌరిస్సావాన్ అస్మాన్ సోజః పృతనాసు దేహి. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. ఓం అభాగసన్నపపరేత్ అస్మిత్ వక్రత్వాత్ విషస్య ప్రచేతః తంత్వా మన్య అక్రతుర్జీలాః స్వాతనోర్ బలదేయాయమేహి. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. ముఖే ఆచమనీయం సమర్పయామి. ఓం అయంతే అస్మ్యుపమే యర్వాంగ్ ప్రతీచీనః సౌరే విశ్వదాయః మన్య వజ్రన్నభిమామామవృస్వాహనః వదస్యో ఋతవోऽధ్యాపేః. ఓం మన్యదేవతా హనుమదేవతాయై నమః. స్నానార్థం మధుపర్కం సమర్పయామి. ఓం అభిప్రేహి దక్షిణతో భవామేదా వృత్రాని జంగనా వభూరి జుహోమి తే దర్ణం మధ్వో అగ్రముబావుపాంశు ప్రథమా పిభావా. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. పంచామృత స్నానం శుద్ధోదక స్నానం సమర్పయామి. ఓం త్వయా మన్యో సరతమార్జంతో అర్షమానాసో దృశితామరుత్వాః తిగ్మేశవ ఆయుధా సంశిషాన అభిప్రయన్నతునరో అగ్నిరూపాః. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. వస్త్రం సమర్పయామి. ఓం అగ్నిరివ మన్యోత్విషితసహస్రసేనానీర్నః సౌరే హూతయేది హత్వాయ శత్రూన్ విభజస్వ వేదావోజమిమానో విమృదో అనుధస్వ. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. యజ్ఞోపవీతం సమర్పయామి. ఓం సహస్వమన్యో అభిమాతిమస్మే హృజనం మృణనం ప్రమనన్ ప్రేయిష్యత్రూన్ ఉగ్రంతే పాజో నన్వారుద్రేవ శివశన్న నయస ఏకజత్వం. ఓం మన్యుర్దేవతా హనుమదేవతాయై నమః. గంధం సమర్పయామి.
ఓం ఏకో బహూనామసి మన్యవీలితో విషం విషం యుదయే సంశిషారే అకృత్తరుక్త్వయా వయం జిమంతం ఘోషం విజయాయ కృణ్మయే. ఓం అన్యదేవతాన్మదేవతాయై నమః పుష్పం సమర్పయామి. ఓం విజేషకృదింద్ర ఇవానవ బ్రవో ఓస్మాకం మన్యో అతి పాపవేహ ప్రియంతే నామ సౌహే గృణీమసి విద్మాతముత్స్యయత ఆబభూత. ఓం యత ఆబభూత. ఓం అన్యదేవతాన్మదేవతాయై నమః ధూపం సమర్పయామి. ఓం ఆభూత్యా సహజా వజ్రసాయక సహో బిభర్ష విభూత ఉత్తరం కృత్వా నో మన్యో సహ మేద్యే దిమాధనస్య పురోహూత సంసృజి. ఓం అన్యదేవతాన్మదేవతాయై నమః దీపం సమర్పయామి. ఓం సంసృష్టందనముభయం సమాకృతమస్మభ్యం దత్తాం వరనష్టమన్యో భియంధదానవృదయేషు శత్రవపరాజితాసో అపనిలయంతాం. ఓం అన్యదేవతాన్మదేవతాయై నమః నైవేద్యం సమర్పయామి. ఓం పూయీఫలస్య కర్పూరైర్నాగవెల్లి దళైర్యుతాం ముక్తాచూర్ణేన సంయుక్తం తాంబూలం ప్రతిగృహ్యతాం. తాంబూలం సమర్పయామి. ఓం హిరణ్యగర్భగర్భస్థమేమ బీజం విభావసు అనంతపుణ్యవలహతశ్యాంజిం ప్రయచ్చ మే సువర్ణపుష్పదక్షిణాన్ సమర్పయామి. ఓం ఆవహం దేవి తన్వానా కుర్వానా చీరమాత్మనః వాసాగుంసి మమ గామశ్చ అన్నపానే చ సర్వదా తతో మే శ్రియమావహ. నీరాజనం సమర్పయామి. ఓం వాయుపుత్రాయ విద్మహే ఆంజనేయాయ ధీమహే తన్నో హనుమత్ ప్రచోదయాత్. ఓం అన్యదేవతాన్మదేవతాయై నమః మంత్రపుష్పం సమర్పయామి. ఓం యాని కాని చ పాపాని జన్మహంతర కృతాని చ తాని తాని ప్రణశ్యంజ ప్రదక్షిణా పదే పదే పాపోహం పాపకర్మాణం పాపాత్మం పాపసంభవ త్రాయిమాం కృపయా దేవ శరణాగతవత్సలాః. అన్యథా శరణం నాస్తి త్వమేవ శరణం మమ తస్మాత్ కారుణ్య భావేన రక్ష రక్ష కపీశ్వరా. ఓం అన్యదేవతా హనుమదేవతాయై నమః ప్రదక్షిణ నమస్కారాన్ సమర్పయామి. తతః యథాశక్తి మూలమంత్రం జపేత్. ఓం ఓం ఆం హ్రీం హరిమరకట హ్రీం శ్రీం మర్కటాయ స్వాహా. హరి ఓం తతః పారాయణాభిషేకం కుర్యాత్. ఓం యస్తే మన్యో ఇతి చతుర్దశస్య సూక్తస్య తాపసమన్యు ఋషిః శ్రీవీరహనుమాన్మన్యుర్దేవతా త్రిష్టుప్ఛందః మన్యురింద్రో మన్యురేవాసదేవో మన్యుర్హోతావరుణో జాతవేదః మన్యం విషయీలతే మానుషీర్యాః పాయినో మన్యో తపసా సజోషాః ఇతి బీజం అబీహ మన్యో తపసస్తవీయాన్ తపసా యుజా విజయీ శత్రూన్ అమిత్రః వృత్రః దస్యః చ విశ్వావసూన్యాభరా త్వన్నాః ఇతి శక్తిః. ఓం సంసృష్టందనముభయం సమాకృతమస్మభ్యం దత్తాం వరనష్టమన్యోః భియందధానహృదయేషు శత్రవపరాజితాసో అపనిలయంతాం ఇతి కీలకం. శ్రీ వీర హనుమాన్ దేవతా ప్రీత్యర్థే జపే వినియోగः. ఓం సంసృష్టం ధనం ఓం రాం అంగుష్టాభ్యా నమః ఉభయం సమాకృతం ఓం హ్రీం తర్జనీభ్యా నమః అస్మభ్యం దత్తాం ఓం రూం మధ్యమాభ్యాం నమః వరనష్టమన్యోః ఓం హ్రైం అనామికాభ్యా నమః బిహందదానహృదయేషు ఓం రౌః కనిష్ఠికాభ్యా నమః శత్రవపరాజితాసో అపనిలయంతాం ఓం రాహః కరతలవృష్టాభ్యా నమః ఓం సంసృష్టం ధనం ఓం రాం హృదయాయ నమః ఓం ఉభయం సమాకృతం ఓం హ్రీం శిరసే స్వాహా అస్మభ్యం దత్తాం ఓం రూం శిఖాయై వషడ్ వరనష్టమన్యోః ఓం హ్రైం కవచాయ
बियन्ददानहृदयेषु ॐ रौः नेत्रत्रयाय वषट् शत्रवःपरः आजितासोपनिलयन्ताम् ॐ राहः अस्त्राय पटुः भूर्भवस्वरोमिति दिग्बन्धः भूर्भवस्वरोमिति दिग्बन्धः ध्यानं भूर्भवस्वरोमिति दिग्बन्धः ध्यानं ज्वलानार्काप्रतीकाशं जटामकुटमण्डितं ब्रह्मश्रियविराजन्तं दीप्यमानं मुकाम्बुजं पद्मासने सुखासीनं ध्यायेत्थं तेनमुद्रयाः ध्यायेत्थं तापसम्मन्युं मालाभीष्टवरप्रदं दंष्ट्राकरालवदनं ज्वालामालाशिरोरुहं कपालकृत्तिकाहस्तम् उग्रं मन्युं महेश्वरम् इन्द्रमैरावतारूढं मरुद्गणनिषेवितं सहस्राक्षसहस्रेष्ठं ध्यायश्चत्रुनिवारणं लम् इत्यादि पंचपूजां कुर्यात् लम् इत्यादि पंचपूजां कुर्यात् अतः सूक्तप्रारम्भः अथ पादरुचाः ॐ रां ह्रीं यं रं खें खेमुहन् यस्ते मन्यो विदद्वज्रसायका येषे हि आं ह्रीं हरिमर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपरः आजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें सह वोजः पुष्यति विश्वमानुषको येषे हि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें सा श्यामदा समार्यं त्वया युजा येषेषि आं ह्रीं हरिमर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपरः आजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें सहस्कृतेन सहसा सहस्वताः येषेषि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपरः आजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें मन्युरिन्द्रो मन्युरेवासदेवाः येषे हि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें मन्युर्होतावर्णो जातवेदाः येषे हेषि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपरः आजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें मन्यं विषईलते मानुषीर्याः येषेषि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें पाहि नो मन्यो तव सा सजोषाः येषेषि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवःपरः आजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विशोजैः ॐ रां ह्रीं यं रं खें खें अभीमन्यो तव सस्तवीयान् येषेषि आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा
क्रों ह्रीं यं रं खें खें शत्रवः पराजिता स्वापनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें तपसा यव्यये शत्रून् येषेषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजिता अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें अमित्रः वृत्रः दस्या च येषेषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजिता स्वनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें विश्वावसोऽन्यावरात्मन्नाः येषेषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजिता अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें त्वं हिमन्याभिभूत्योजाः येषेः आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें स्वयंभूर्भवो अभिमातिशाः येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें विश्वचर्षनिस्सौरिस्सहावान् येषेषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें अस्मान् सोऽजप्रतनासुदेः येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें अभागस्सन्नपपरेतो अस्मि येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें तव कृत्वा तविहस्य प्रचेतः येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आं अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें तन्त्वामन्यो अक्रतुर्जिहीलाः येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आं अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें स्वातनुर्बलदेयाय मेहि येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं खें खें अयन्ते अस्म्युपमे यर्वाङ्घ येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि
ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें प्रतीचीरः सौरे विश्वदायः। ये शेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवपराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें मन्या वज्रिन्नभिमामावरत्। येष्येषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें सहनावदस्य रथभोज्यापेः। येष्येषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें अभिप्रीहि दक्षिणतो भवामेधाः। ये शेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें वृत्राणि जङ्गना भवोरे। ये शेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें जुहोमि ते दर्नं मध्वो अग्रम्। ये शेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें उपांशु प्रथमः पिबावा। ये शेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें त्वया मन्यो सरतमार्जन्तः। ये शेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें हर्षमानासो दृशिता मरुत्वाः। ये शेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें तिग्मेशव आयुधा संशिशान। ये शेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें अभेप्रयन्नतु नरो अग्निरूपाः। ये शेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनेसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्। क्रों यं रं खें खें अवब्रह्माद्विषोजैः। ॐ रां ह्रीं यं रं खें खें अग्निरिव मन्यात् विशतसहस्वा। ये शेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा। क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम्
आम अंजनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें सेनानीर्नः सौरेहूतये येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें हत्वा यशत्रून् विभजस्व वेदाः येष्येहि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें ओझमिमान् विमृधो नुदस्व येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें सहस्वमन्य अभिमातिमस्मे येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें रुजन् मृणन् प्रमनन् प्रेष्यत्रून् येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें उग्रन्ते पाजो नन्वाररुद्रे येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें वशी वशन्नयस एकजत्वाः येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः ॐ अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें एको बहुरामसि मन्यविलेताः येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें विषं युधये संशिशादि येष्येहि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें अकृत्तर्त्वया युजा वयं येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः अवब्रह्माद्विषोजैः ॐ रां ह्रीं यं रं कें कें जिमन्थं घोषं विजयाय कृन्मये येष्येषि आम्रीमर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं कें कें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं कें कें अवब्रह्माद्विषोजैः
नव ब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें विजेशकृदिन्द्र इवानवभ्रवाः येषेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें अस्माकमन्यो अतिपापवेगा येष्येहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें प्रियन्ते नाम सौरे गृणीमसि येषेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें विज्ञातमत्स्यै यथा बभूता येषेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें आभूत्या सहज वज्रसायका येषेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें सहोऽभिवर्ष विभूत उत्तरः येषेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें कृत्वा नो मन्यो सामेद्येति येषेहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें महाधनस्य पुरुहूत संसृजी येष्येहि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें संसृष्टन्दनमुभयं समाकृतं येष्येषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें अस्मभ्यं दत्तां वरनश्च मन्योः येषेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषो जय ॐ रां ह्रीं यं रं खें खें भिजन्धदान हृदयेषु येषेषि आं ह्रीं मर्मर्कटरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें
अवब्रह्माद्विषोजये ॐ ह्रां ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् ये हि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहे ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें अवब्रह्माद्विषोजयेः इति पादरुचा। ॐ अथ अर्धरुचा क्रों ॐ आं ह्रीं यं रं खें खें यस्ते मन्या वेदद्वज्रसायकसहभोजः पुष्यति विश्वमानुषक् एषेः आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आम् अञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें सा श्यामदा समार्यन्त्वया सहस्कृतेन सहसा सहस्वताः गेष्येषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें मन्युरिन्द्रो मन्युरेव स देवो मन्युर्होतावरुणो जातवेदाः एषेः आं ह्रीं मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें मन्यं विषयीलते मानुषीर्याः पायिनो मन्यो तपसा सजोषाः एष्येषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें अभिमन्यो तवसस्तवीयान् तपसा युजा विजयः शत्रून् येषेः आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें अमित्रः वृत्रः दस्युः च विश्वावसोऽन्यापरात्वन्नाः एषेः आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें त्वं हिमन्य अभिभूत्योजाः स्वयं भूर्भावो अभिमातिशाः येषेः आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा
क्रों ह्रीं यं रं खें खें बिहन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें विश्वचर्षनिस्सौर्सहावान् अस्मान् सोजप्रतनासु देहे येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें अभागस्सन्नपपरेतो अस्मित्तवक्रत्वा तविषस्य प्रचेतः येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि द्विषोजैः क्रों ॐ आं ह्रीं यं रं खें खें तन्त्वामन्य अक्रतुर्जिहीलाः स्वातनोर्बलदेयाय मेः येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि न्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें अयन्ते अस्म्युपमे यर्वाङ् अयन्ते अस्म्युपमे यर्वाङ् प्रतीजेनः सौरे विश्वरायः येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें मन्या वज्रन्नभिमामामवरस्वानावदस्यं ऋतवोऽद्यापेहि येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा आं ह्रीं ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्गना बभूरि येष्येषि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें जुहोमि ते दर्नं मध्वो अग्रमुपांशुप्रथमा पिबावा येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें त्वया मन्यो सरदमार्जन्तो हर्षमानासो दृशितामरुत्वाः येष्येहि आं ह्रीं मर्मर्गडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्तु सर्वबीजान्यवब्रह्माद्विषो जहि क्रों ॐ आं ह्रीं यं रं खें खें तिग्मेशव आयुधा संशिशाना
अभिप्रयन्नतु नरो अग्निरूपाः ये शेषि आम्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं अग्निरिव मन्योत्विषितसहस्रसेनानीर्णः सौरे हूतयेरि ये शेषि आं ह्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्तु सर्वबीजान्यवब्रह्माद्विषोजैः न्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं हत्वाय शत्रून् विभजस्व वेदापोजोमिमानो विमृदुः नुदस्व ये शेषि आं ह्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं सहस्वमन्य अभिमातिमस्मे रुजनमृणन् प्रमुनन् प्रेयि शत्रून् ये शेहि आं ह्रीं मर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्तु सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं उग्रन्ते पाशोऽनन्वारो रुद्रे वशी वशन्न नयस एकजत्वः ये शेषि आं ह्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्त सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं एको बहुनामसि मन्यवीलितो विषं युधये संशिशादि ये शेषि आं ह्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्तु सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं अकृत्थर्त्वय्यायुजा वयं जुमन्तं घोषं विजयाय कृण्महे ये शेषि आं ह्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें किं रोहन्तु सर्वबीजान्यवब्रह्माद्विषोजैः क्रों ॐ आं ह्रीं यं रं खें किं विजेशकृदिन्द्र इवानव ब्रवो अस्माकमन्य गतिपा भवेह ये शेषि आं ह्रीमर्मर्गणरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें किं बिह्यन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात्
क्रों यं रं खें खें रोहन्त सर्वबीजान्यव ब्रह्मा द्विषो जैः क्रों ॐ आं ह्रीं यं रं खें खें प्रियन्ते नाम सौरे वृणीमसि विद्मातमुत्सै यदा बभूता येष्येषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यव ब्रह्मा द्विषो जैः न्यव ब्रह्मा द्विषो जैः क्रों ॐ आं ह्रीं यं रं खें खें अभूत्या सहजा वज्रसायकसहो विमर्श विभूत उत्तरः येषेहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजा न्यव ब्रह्मा द्विषो जैः न्यव ब्रह्मा द्विषो जैः क्रों न्यव ब्रह्मा द्विषो जैः क्रों ॐ आं ह्रीं यं रं खें खें कृत्वा नो मन्योसा मेद्ये दिमादनस्य पुरुहूत संसृजी येष्येषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यव ब्रह्मा द्विषो जैः न्यव ब्रह्मा द्विषो जैः क्रों ॐ आं ह्रीं यं रं खें खें संसृष्टन्दनमुभयं समाकृतमस्मभ्यं दत्तां वरुणष्टमन्योः येष्येषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यव ब्रह्मा द्विषो जैः क्रों ॐ आं ह्रीं यं रं खें खें क्रों ॐ आं ह्रीं यं रं खें खें भ्यन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् येष्येहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें बिहन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें रोहन्त सर्वबीजान्यव ब्रह्मा द्विषो जैः न्यव ब्रह्मा द्विषो जैः हरिः ॐ अथ ऋचविदानम् क्रों ॐ आं ह्रीं यं रं खें खें यस्ते मन्यो विदद्वज्रसायकसः ओजः पुष्यति विश्वमानुषको ॐ ह्रीं सा श्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वताः येष्येहि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्दनमुभयं समाकृतमस्मभ्यं दत्तां वरुणश्च मन्योः बिहन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनी सुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु ते विभावर्दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजा नियवब्रह्मा द्विषो जैः क्रों आं पिशङ्गभृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निवराय क्रों ॐ आं ह्रीं यं रं खें खें
मन्युरिन्द्रो मन्युरेवासदेवो मन्युर्होतावरुणो जातवेदाः ॐ ह्रीं मन्युं विष ईलते मानुषैर्यः पायिनो मन्यो तपसा सजोषाः येष्येषि आं ह्रीं मरमरकडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें केमः संसृष्टन्दनमभयं समाकृतमस्मभ्यं दत्तां वरुणष्टमन्योः बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खेमः आं वर्षन्तु देवी भावर्दिवो अभ्रस्य विद्युताः रोहन्त सर्वबीजान्यव ब्रह्माद्विषो जये क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निवराहाय क्रों ॐ आं ह्रीं यं रं खें खेमः अवीहेमन्यो तवसस्तवीयान् तपसा युजाव्यये शत्रून् ॐ ह्रीं अमित्राः वृत्राः दस्यः च विश्वावसुन्याभरात्वन्नाः येषेहि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खेमः संसृष्टन्दनमभयं समावृतमस्मभ्यं दत्तां वरुणष्टमन्योः बियन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खेमः आं वर्षन्तु देवी भावर्दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जहि क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निवरायाः क्रों ॐ आं ह्रीं यं रं खें खेमः त्वं विमन्या विभूत्योजाः स्वयं भूर्भामो अभिमातिशाः ॐ ह्रीं विश्वचर्षनिस्सौरिस्सहावान् अस्मान् सोऽयः प्रतनासु देहे येष्येषि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खेमः संसृष्टन्दनमभयं समाकृतमस्मभ्यं दत्तां वरुणष्टमन्योः बियन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जये क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निवराहाय क्रों ॐ आं ह्रीं यं रं खें खेमः क्रों ॐ आं ह्रीं यं रं खें खेमः अभागस्सन्नपपरे तस्मै तव कृत्वा तविषस्य प्रचेताः ॐ ह्रीं तन्त्वामन्यो अक्रतुर्जीलाः स्वातनोर्बलदेयायमेहि येष्येषि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्दनमभयं समाकृतमस्मभ्यं दत्तां वरुणष्टमन्योः बिहन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जये क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निवराहायाः क्रों ॐ आं ह्रीं यं रं खें खें अयन्ते अस्म्यपमे अर्वां प्रतीजेन सौरे विश्वदायाः ॐ ह्रीं मन्या वज्रन्नभिमामामवोरस्वानावदस्य हृदवोऽद्यापेः येष्येहि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्दनमभयं समाकृतमस्मभ्यं दत्तां वरुणष्टमन्योः बियन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्दिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जये क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणाः सर्वं रक्षो निवराहायः
क्रों वो मां ह्रीं यं रं खें खें अभिप्रेहि दक्षिणतो भवामेधावृत्राणि जङ्गना वपुरे गों ह्रीं जुहोमि देदर्नं मध्वो अग्रमुपा उपांशप्रथमा पिबावाः ये शेषि आम्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्तरमभयं समाकृतमस्मभ्यन्दतामरणष्टवन्योः बिहन्धदानवृदयेषु शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी बाभर्जो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जैः क्रों आं पिशङ्गवृष्टिप्रमृणां पिशाचमिन्द्रसंवृणा सर्वं रक्षो निभरायः क्रों वो मां ह्रीं यं रं खें खें त्वया मन्यो सरतमार्यन्तु अर्षमाना त्वया मन्यो सरतमार्यन्तु अर्षमानासो दृष्टा मरुत्वाः ॐ ह्रीं तिग्मीशवायुधा संशिशानाभे प्रयन्नतु नरो अग्निरूपाः ये शेषि आम्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्तरमभयं समाकृतमस्मभ्यन्दतामरणष्टवन्योः बियन्ददानवृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्जो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जैः क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निबराहायः क्रों वो मां ह्रीं यं रं खें खें अग्निरिव मन्यो त्रिशितसा स्वसेनानीर्णः सौरे हूतयेरि ॐ ह्रीं हत्वाय शत्रून् विभजस्व वेदावोजमिमान् विमृधोऽनुदस्वाहा ये शेषि आम्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्तरमभयं समाकृतमस्मभ्यन्दतामरणष्टवन्योः बियन्ददानवृदयेषु शत्रवः पराजितासु अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्जो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जैः क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निबराहायः क्रों वो मां ह्रीं यं रं खें खें सहस्वमन्याभिमातिमस्मेर्जनमृणन् प्रमनन्त्रैः शत्रून् ॐ ह्रीं उग्रन्ते पाजो नन्वार रुद्रेव शैवशन्न नयस एकजत्वाः ये शेषि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्तरमभयं समाकृतमस्मभ्यन्दतामरणष्टवन्योः बिहन्ददानवृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्धिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जैः क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निबराहायः क्रों वो मां ह्रीं यं रं खें खें एको बहूनामसि मन्यवीलितो विषं यदये संशिशारिः ॐ ह्रीं अकृतर्त्वया युजा वयं जिमन्तं घोषं विजयाय कृण्महे ये शेषि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें खें संसृष्टन्तरमभयं समाकृतमस्मभ्यन्दतामरणष्टवन्योः बिहन्ददानवृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें खें आं वर्षन्तु देवी भावर्जो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यव ब्रह्माद्विषो जैः क्रों आं पिशङ्गवृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निबराहायः क्रों वो मां ह्रीं यं रं खें खें विजेशकृदिन्द्र इवानवः भ्रवो अस्माकं मन्य अतिपा भवेह ॐ ह्रीं प्रियन्ते नाम सौरे गृणीमसि विद्मातमुत्सेयत आभवोथा ये शेषि आं ह्रीं मर्मर्कडरीं श्रीं मर्कटाय स्वाहा
क्रों ह्रीं यं रं खें कें संसृष्टन्तरमुभयं सभाकृतवस्मभ्यन्दतां वरनष्टमन्योः बियन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें कें आं वर्षन्त ते विभावर्दिवो अभ्रस्य विज्जिताः रोहन्त सर्वबीजान्यव ब्रह्माद्विशोजैः क्रों आं पिशङ्गपुष्टिप्रमृणं पिशाचमिन्द्रसंवृण सर्वं रक्षो निवराहया क्रों वो मां ह्रीं यं रं खें कें अभूत्या सहजा वज्रसायकसहो बिभर्ष विभूत उत्तरम् ॐ ह्रीं कृत्वा नो मन्यो सामेद्ये दिमादनस्य पुरोत संसृजे ये शेषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें कें संसृष्टन्तरमुभयं समाकृतवस्मभ्यन्दतां वर्णष्टमन्योः बियन्धदानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें कें आं वर्षन्त देवी भावर्जो अभ्रस्य विज्जिताः रोहन्त सर्वबीजा न्यवब्रह्मा द्विषोजैः क्रों आं पिशङ्गपृष्टिप्रमृणं क्रों आं पिशङ्गपृष्टिप्रमृणं पिशाचमिन्द्रसंवृणा सर्वं रक्षो निवराहयः क्रों ॐ आं ह्रीं यं रं खें कें संसृष्टन्तरमुभयं समाकृतमस्मभ्यन्दतां वर्णष्टमन्योः क्रों ॐ आं ह्रीं यं रं खें कें संसृष्टन्तरमुभयं समाकृतमस्मभ्यन्दतां वर्णष्टमन्योः ॐ ह्रीं बियन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्तां ये शेषि आं ह्रीं मर्मर्कट ह्रीं श्रीं मर्कटाय स्वाहा क्रों ह्रीं यं रं खें कें संसृष्टन्तरमुभयं समाकृतमस्मभ्यन्दतां वर्णष्टमन्योः बियन्ददानहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् आमञ्जनीसुताय विद्महे वायुपुत्राय धीमहि ह्रीं श्रीं तन्नो हनुमान् प्रचोदयात् क्रों यं रं खें कें आं वर्षन्त देवी भावर्जो अभ्रस्य विज्जिताः रोहन्त सर्वबीजा न्यवब्रह्माद्विशोजैः क्रों आं पिशङ्गपृष्टिप्रमृणं पिशाचमिन्द्रसंवृण सर्वं रक्षो निवराहयः इति पाद अर्धरुचविधानं सम्पूर्णम् इति पाद अर्थरुचलविधानं सम्पूर्णम् विधानं सम्पूर्णम् इति मन्युसूक्तं विष्णुर्विष्णुर्विष्णु हरेः ॐ इति मन्युसूक्तम् ॐ यस्ते मन्यो विदद्वज्रसायकसह ओजः पुष्यति विश्वमानुषको साश्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरे वासदेवो मन्युर्होता वरुणो जातवेदाः मन्यं विषईलते मानुषीर्यः पायिनो मन्यो तपसा सजोषाः अभीः मन्यो तपसस्तवीयान् तपसा युजा विजये शत्रून् अमित्रः वृत्रः दस्यः च विश्वावसोऽन्याभरात्वन्नाः त्वं भिमन्य अभिभूत्यो जाः स्वयंभूर्भमो अभिमातिशाः विश्वचर्षनिःसौरिस्सहावान् अस्मान् सोजः पृतनासु देहि अभागः सन्नः पपरेतो अस्मित्तव क्रत्वात् विषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जिहीलाहं स्वातनुर्बलदेयायमेहि अयन्ते अस्म्युपमे एर्वाङ् प्रतीचीनः सौर्य विश्वधायः मन्यो वज्रिन्नभिमामामवौरस्वानः वदस्यो ऋतवोऽद्यापेः
अभिप्रेहि दक्षिणतो भवामेधा वृत्राणि जङ्गना वपुरी जुहोमि ते दर्णमध्वाग्रमुवा उपांश प्रथमापि भावा त्वया मन्यो सरथमार्जन्तो अर्षमानासो दुषिता मरुत्वा तिग्मीशव आयुधा संशिशान अभिप्रयन्न तुनरो अग्निरूपाः अग्निरिव मन्यो त्रिशितसहस्रसेनानीर्णः सौरे भूतयेरि हत्वा यशत्रून् विभजस्व वेदा ओजमिमानो विमृदो नुदस्व सहस्वमन्यो अभिमातिमस्मे हृजन मृणन प्रमनन प्रेयशत्रून् उग्रन्ते पाजो नन्वारुरुद्रेव शिवशन्न नयस एकजध्वः एको बहुनामसि मन्यवीलितो विषं युदये संशिशारि अकृत्तर्त्वय्या युजा वयं जुमन्थं घोषं विजयाय कृन्महे विजयशाकृतीन्द्र इवानभब्रवो अस्माकं मध्यो अटिपापवेधा प्रियन्ते नाम सहरे गृणीमसि विद्नातमत्स्यै यत अबभूता अभूत्या सहजा वज्रसायकसहो बिभर्ष विभूत उत्तरं कृत्वा नो मन्यो सह मेद्ये दिमादनस्य पुरोहूत संसृजी ॐ संसृष्टन्दनमुभयः समाकृतमस्मभ्यं दत्तां वर्णष्टमन्योः भियन्ददान हृदयेषु शत्रवः पराजितासो अपनिलयन्तां दन्वनागा दन्वनाजिञ्जयेव दन्वना तीव्रा समदोजेम धनशत्रोरपकामं कृणोति दन्वना सर्वः प्रदिशो जयेमाः ॐ शुभं शुभं शान्ता पृथ्वी शिवमन्तरिक्षं द्यौर्नो देव्यभयन्नो अस्तु शिवादिशः प्रदिशा उद्दिशो न आपो विद्युतपरिपान्थु सर्वतः शान्तिः యారో చూపించిన దాని మీద వస్తే సబ్స్క్రైబ్ అవుతుంది. సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.